येनाक्षरसमां नाममधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च नैर्गुण्ये महर्षिभिरहर्तिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरा। आरम्भं कुर्मः। इस्मन् त्रन् क्विषु च इति सूत्रे अस्माकं चर्चा चलति। इस मन त्रन् अनन्तरं क्विप् एतेषु प्रत्ययेषु परेषु इति उक्तविषयः। तन्मध्ये पूर्वसूत्राणां स्मरणमपि तथाचार्यः करोति। तत्र अनुनासिकस्य क्विचलोः इति सूत्रं तत्र चर्चितम् अस्माभिः। तदनन्तरं ह्यः तु छ्वोः षूडनुनासिकस्य इति सूत्रमपि अस्माभिः उक्तम्। ऊट् प्रत्ययविधायकसूत्रमस्ति। छ्वोः षूडनुनासिके च इति अस्ति तत्र। छ्वोः षूडनुनासिके इत्यत्र तत्र ऊट् प्रत्ययविधायकं सूत्रमस्ति। तत्र तुकागमसहितस्य छस्य वस्य वा क्रमाद् छस्य व छ इति भवति, अनन्तरं वकारस्य उठ् इति भवति। एतौ आदेशौ स्तः अनुनासिके क्वौ छलादौ च किङिति इति उक्तम्। एतावत्पर्यन्तम् अहं ह्यः विवरणं कृतवान्। तदनन्तरं पुनः तस्य उदाहरणं पश्यामः। कारण किप् प्रत्ययविधायक उदाहरणानि किबन्ध उदाहरणानि अत्र दत्तानि सन्ति। तत्र यत्र कश्चन भेदः भवति, रूपे किञ्चित् भेदः अस्ति, तादृशं विशेषतया आचार्यः तत्र कथयति। तत्र उदाहरणं प्रथममस्ति, तत्र जूः इति उदाहरणं पश्यतु। तत्र जूः जुरौ जूरौ जूरः इति तत्र अस्ति। जूः जूरौ जूरः इति सिद्धरूपम् अस्ति तत्र। न क्षम्यताम्, तदपूर्वम् अक्षद्यूः इति तस्य उदाहरणमस्ति। अक्षद्यूः इति जूः इति अपर उदाहरणमस्ति। अन्यत् तत् मध्ये एकं सूत्रम् इतोपि अस्माभिः द्रष्टव्यमस्ति। अक्षद्यूः इति उदाहरणम्। अक्षद्यूः इति उदाहरणे तत्र किं भवति? तत्र अक्षद्यूः इति सिद्धरूपं। तत्र अक्षैः दीव्यति, अक्षैः दीव्यति इति लौकिकविग्रहः। अक्षः नाम तद् चतुरङ्गक्रीडायां यत् स्थापयति तत् पास् पास्। दिवधातु दिवक्रीडा विजिगीषा इत्यादि अर्थ दिवधातु एतः पूर्वम् अस्माभिः दृष्टमस्ति। दिवधातु अस्माभिः दृष्टं, बहु दीर्घ लक्षणं तत्र अर्थाः सन्ति। क्रीडा विजिगीषा इत्यादि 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 अर्थाः भवन्ति दिवधातु। तद् तत्र एवं भवति। दिव क्रीडा विजिगीषा व्यवहार द्युति स्तुति मोद मत स्वप्न कांति गतिषु इति दिवादिगण पठित धातु अस्ति। पश्यतु, दीर्घ बहवः अर्थाः सन्ति दिवधातोः। क्रीडा विजिगीषा व्यवहार द्युति स्तुति मोद मत स्वप्न कांति गतिषु एतेषु अर्थेषु दिवधातोः प्रयोगः भवति। तर्हि अक्षैः दीव्यति इति उदाहरणम्। अक्षैः दीव्यति इत्यत्र किं भवति? तत्र अक्षैः दीव्यति इत्यत्र अलौकिकविग्रहः करणीयः। अलौकिकविग्रहः कथं भवति? अलौकिकविग्रहः तु एवमस्ति। अक्षैः इति
अक्षशब्दः अक्षशब्दः अक्षैः इति अस्ति, तर्हि कथं भवति? भिस् इति प्रत्ययः, तृतीय बहुवचनं। तदनन्तरं दिव इति धातु, तदनन्तरं किप्च इति सूत्रेण किप् प्रत्ययः इति अलौकिकविग्रहः। किप्च इति सूत्रेण सूत्रं तदेव स्मरति, प्रकृतं किप्च इति सूत्रं स्मरति। अस्मिन् प्रकरणे किप्च इति सूत्रेण किप् प्रत्ययः भवति। तर्हि किप् प्रत्ययः भवति चेत् किप् सर्वापहारी, तदनन्तरं भिस् तस्यापि लोपः भवति। तर्हि तत्र अक्ष अक्ष इति भवति, अनन्तरं तत्र दिव धातु भवति। एवं भवति, अक्ष दिव इति तिष्ठति। किप् सर्वापहारी अस्ति। अक्षदिव इति स्थितिः तत्र एवं भवति, च्वोः षूडनुनासिके इति सूत्रेण तत्र किं भवति? तत्र वकारस्य स्थाने तत्र ऊठ् इति आदेशः भवति। वकारस्य स्थाने ऊठ् आदेशः भवति। पूर्वं सूत्रं तदस्माभिः दृष्टं, च्वोः षूडनुनासिके इति तत्र भवति। तत्र किं भवति? अक्षदिव अत्र छोः षूडनुनासिके इति सूत्रेण तत्र किं भवति? वकारस्य स्थाने तत्र किं भवति? ऊठागमः भवति। ऊठागमः भवति चेत् ठकारः इत् भवति। ठकारः इत् भवति चेत् कथं भवति? अक्ष अनन्तरं दि अनन्तरं इति भवति। वकारस्य स्थाने ऊठ्, ठ इत्यस्य तत्र लोपः, अनुबन्धलोपः भवति। तर्हि दि ऊ इति भवति। वकारस्य स्थाने ऊ इति भवति। तदनन्तरं किं भवति? दि प्लस् ऊ किं भवति? द्यू इति भवति। इको यणचि इति यणादेशः। अक्ष एवं भवति। अक्ष द्यू इति भवति। अक्षद्यु मिलित्वा किं भवति? अक्षद्यू इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य ऋत्वे विसर्गे किं भवति? अक्षद्यूः इति भवति। इति अक्षद्यूः इति सिद्धरूपं भवति। अक्षद्यूः इति सिद्धरूपं भवति तत्र। एवम् अक्षैः दीव्यति इति यः सः अक्षद्यूः इति तत्र तस्य शब्दनिष्पत्तिः स्वादिकार्ये अक्षद्यूः इति रूपं भवति। एतदनन्तरम् ऊठ् प्रत्ययविधायकम् अपरम् एकं सूत्रमपि आचार्यः अत्र स्मारयति। किं सूत्रमस्ति? तत्र ज्वर त्वर श्रिव्यमिववामुपधायाश्च इति एकं सूत्रम्। सूत्रसङ्ख्यामनुसृत्य वयम् एकवारं सूत्रं पश्यामः। 2654 पश्यतु, एतत् सूत्रमस्ति। तत्र किं सूत्रमस्ति? ज्वर त्वर श्रिव इति भवति। श्रिवि ज्वर त्वर श्रिवि अव मवाम् उबधायाः च इति। अत्रापि एवमेवमस्ति। अनेन सूत्रेणापि ऊठ् आदेशः भवति। केषां ज्वर त्वर श्रिवि अव मव इत्येतेषाम् अङ्गानां वकारस्य उपधायाश्च स्थाने ऊठ् इति अयम् आदेशः भवति। कौ परतः अनुनासिके झलादौ च किङिति। तदनुनासिके झलादौ च किङिति इति सर्वं पार्श्वे स्थापयतु। इदानीं सद्य क्वौ किप् प्रत्यये परे किं भवति? ज्वर त्वर श्रिवि अव मव इत्येतेषाम् अङ्गानां वकारस्य उपधायाश्च, वकारस्यापि भवति उपधायाश्च भवति। किं भवति? तत्र वकारस्य उपधायाश्च तत्र किं भवति? स्थाने ऊठ् इत्ययम् आदेशः भवति इति उक्तम्। तत्र एवमस्ति, वकारः उपधा
द्वयोः स्थाने ऊठ् इति भवति इति उक्तं। द्वयोः स्थाने ऊठ् इति आदेशः भवति। तर्हि तत्र किं भवति? तत्र उदाहरणं पश्यामः। इदानीम् एतत् सूत्रं सान्दर्भिकं सूत्रं, पूर्वं पठितं सूत्रमस्ति, अस्माभिः न स्यात्, परन्तु पुस्तके तु आगतं सूत्रमस्ति, पूर्वप्रकरणेषु आगतं सूत्रं। तेन कारणेन तत्र इदानीम् अधिकविवरणं न करोमि। तत्र पुनः पश्यामः, अग्रे गच्छामः। तदनन्तरं तस्य उदाहरणं जूः, जूरौ, जूरः। तदनन्तरं पुनः अपरम् उदाहरणमपि अस्ति, तूः, स्रूः इत्यादि उदाहरणानि भवन्ति। इत्यादि उदाहरणानि तत्र भवन्ति। तत्र पश्यामः वयं। तत्र धातुं पश्यामः। प्रथमं कः धातुः? तत्र अस्ति ज्वर इति धातु। ज्वर इति धातु। ज्वर धातु कस्मिन् अर्थे? रोगे। ज्वर धातु रोगे इत्यर्थे ज्वर धातु अस्ति। तत्र ज्वरति, ज्वरतः, ज्वरन्ति इति सिद्धरूपं भवति। ज्वरसि, ज्वरतः, ज्वरथ, ज्वरामि, ज्वरावः, ज्वरामः इति सिद्धरूपं। भुवादिगणपठितधातु, परस्मैपदी, अकर्मकधातु, तत्र सेट् इति भवति। ज्वर इति धातु भवति। ज्वर इति धातोः तत्र तत्र साक्षात् धातोः अस्ति ज्वर इति धातु। ज्वर इति धातोः साक्षात् किप् प्रत्ययः एवमस्ति। ज्वर किप् इति भवति। ज्वर किप् इति तिष्ठति। तत्र वकारः अस्ति, ज्वर इति उपधाभूतः। तदनन्तरं वकारः अस्ति, अनन्तरं उपधाभूतः अकारः अपि अस्ति। तत्र वकारः तत्र अस्ति सर्वापहारी, ज्वर इति वकारः, उपधाभूत अकारः, द्वयोः स्थाने तत्र किं किं भवति पश्यामः। ज इति अस्ति, देन् वकार अनन्तरम् अकार, तस्मिन् स्थाने किं भवति? उ। तदनन्तरं किम् अस्ति? र इति भवति। स्पष्टं खलु? तत्र वकार अकारयोः उपधाभूतस्य अकारस्य वकारस्य च स्थाने ऊठ् इति आदेशः भवति। ऊठ् मध्ये ठकारः इत्यस्ति, अवशिष्यते उ। तर्हि किं भवति? ज उ र इति भवति। संहितायां किं भवति? जूर इति भवति। सुप्रत्ययः भवति। सुप्रत्ययस्य लोपः भवति। लोपः भवति चेत् किं भवति? जूर इत्येव भवति। तस्मात् रेफस्य विसर्गे तत्र जूः इति भवति। जूः इति सामान्यतः ज्वरपीडितः, ज्वरबाधितः इत्यर्थे जूः इति शब्दः। जूः, जूरौ, जूरः, जूरं,
जूरौ इति एवं गच्छति, जूरं जूरौ जूरः इति गच्छति। तदनन्तरं पश्यामः इदानीम् एतद् रूपम् अभवत् जूः इति। तदनन्तरम् अग्रिमम् उदाहरणं तत्र दत्तमस्ति। अग्रिमम् उदाहरणमस्ति तूः इति उदाहरणमस्ति। तूः तूः इत्युक्ते एवमेव तूः इति कः धातुः भवति तत्र त्वरा सम्भ्रमे इति धातुः अस्ति। त्वरा सम्भ्रमे यः सर्वदा त्वरां करोति सम्भ्रमं दर्शयति सः तूः इति। यदा सर्वदा एक्सैटेड भवति खलु तत्र तादृशः भवति त्वरा। नित्वरा सम्भ्रमे इति धातु नवीन धातुः अस्ति, तत् पूर्वं तु नागतं। त्वरते त्वरेते त्वरन्ते त्वरसे त्वरेथे त्वरध्वे त्वरे त्वरावहे त्वरावहे। यदा वयं वदामः न त्वरते त्वरते इति प्रयोगः अस्ति, तत्र भुवादिगणे आत्मनेपदी धातुः अस्ति, प्रयोगाः न दृश्यन्ते परन्तु बहवः प्रयोगः तत्र घटादयः मितः इत्यनेन अस्तु। नित्वरा सम्भ्रमे इति अस्ति धातु, पूर्णधातु। नित्वरा सम्भ्रमे इति धातुः अस्ति। नित्वरा सम्भ्रमे नित् अस्ति इति कृत्वा तत्र एवं प्रयोगः भवति। त्वर धातु उदाहरणं पश्यामः। किमस्ति तूः इति अस्ति, तूः इति अस्ति। तत्र त्वरधातोः किप् वस्तुतः एतद् पूर्वं यथा कृतं तदेव। त्वा ऋ इति भवति, तदनन्तरं किप् भवति। तत्र लोपः भवति, तदनन्तरं तत्र त इति तस्य स्थाने वकार अनन्तरम् एतस्य स्थाने उ इति भवति, तदनन्तरं ऋ भवति। तूर् इति भवति, तूर् तूर् इति भवति। तस्मात् पुनः सुप्रत्ययः, सुप्रत्यये ऋत्वे विसर्गे सुप्रत्ययः, सुप्रत्ययस्य लोपे अनन्तरं तू इत्यस्य किं भवति ऋ इत्यस्य विसर्गे तूः इति सिद्धरूपं भवति। एवं तस्य प्रयोगः। एतदेवमस्ति। एवमेवम् अग्रिम उदाहरणानि अस्माभिः द्रष्टव्यानि सन्ति। अग्रिमम् उदाहरणम् अपि एवमेवम् अस्माभिः द्रष्टव्यम्। अग्रिमम् उदाहरणं किमस्ति तत्र केवलं परिचयार्थं वदामि, अन्यप्रक्रिया तु समानमस्ति। स्रः इति अस्ति। स्रः इत्यस्ति चेत् किं भवति? स्रः इति कः धातुः अस्ति? स्रिवु गतिशोषणयोः इति धातुः। स्रिवु गतिशोषणयोः इति धातुः अस्ति। स्रि स्रि इति भवति। एकवारम् एकक्षणं धातुवान् एवं नास्ति। स्रि इति अस्ति खलु, इ ह्रस्वः अस्ति। श्री व इति धातु। श्रीवु गतिशोषणयोः इति धातु, दिवादिगणपठित धातु। पश्यतु, श्रीव्यति, श्रीव्यतः, श्रीव्यन्ति इति गच्छति इति अर्थे अस्ति। गति अपि अस्ति, शोषणमपि अर्थः अस्ति। श्रीव्यति, श्रीव्यतः, श्रीव्यन्ति, श्रीव्यस्ति, श्रीव्यथः, श्रीव्यथ, श्रीव्यामि, श्रीव्यावः, श्रीव्यामः इति सिद्धरूपं। श्रीवु गतिशोषणयोः इति धातु। तस्मात् एवं भवति। अत्रापि एवमेव प्रक्रिया भवति। कथं भवति प्रक्रिया? श्रीव धातु श्रीवधातु अस्ति। श्रीवधातोः किं भवति? किप्पु प्रत्ययः भवति। किप्पु प्रत्ययः भवति। तदनन्तरं श्रीव किं भवति? अत्रापि एवमेवं भवति। श्रीवधातोः स्थाने किं भवति? उ भवति। श्रीवधातु, श्रीवधातोः वकारः
वकारः अनन्तरम् उपधाभूत इकारः एतयोः द्वयोः स्थाने ऊ भवति तर्हि एतस्य कथं करणीयं स र स्र राइट अनन्तरं किं भवति ऊ इति भवति श्रू इति भवति श्रू इति भवति चेत् एवं भवति सिद्धरूपम् एवं प्रातिपदिकं भवति एवं प्रातिपदिकं तस्मात् सुप्रत्ययः सुप्रत्ययस्य ऋत्वे विसर्गे श्रूः इति रूपं श्रूः इति सिद्धरूपं भवति श्रूः एवं तस्य प्रक्रिया भवति जनान् अवति इति किमस्ति ऊठ वृद्धि जनान् अवति इति जनौः जनान् अवति इति जनौः इति सिद्धरूपं जनौः जनौः इत्युक्ते जनानां यः रक्षणं करोति इत्यर्थे जनान् अवति अवति अवधातु अवरक्षणे इति धातु अवरक्षणे धातु वयं दृष्टवन्तः पूर्वम् अवधातु अवति अवरक्षणे इति अस्ति जनान् अवति इत्यर्थे जन इति प्रातिपदिकं केवलम् अलौकिकविग्रहं दर्शयामि जन अनन्तरं किं भवति जनान् इति अस्ति खलु तर्हि शस् इति प्रत्ययः अवधातु अव इति अवरक्षणे अव भवति खलु अव इति धातु तदनन्तरं किप् इति अलौकिकविग्रहः एवम् अलौकिकविग्रहः भवति एतावत् अलौकिकविग्रहः भवति जन शस् अव किप् इति अलौकिकविग्रहः सर्वलोपः भवति चेत् जन अव इति भवति जन अव इति तिष्ठति जन अव इति स्थिते तत्र ज्वर त्वर श्री व्य वि मवामुपधायाश्च इति सूत्रेण ऊठ् भवति चेत् तत्र किं भवति ऊठ् भवति चेत् अव इत्यस्य ऊठ् भवति अव तत्र किं कः शब्दः भवति तत्र पुनः ऊ इति भवति ऊठादेशः भवति चेत् ऊ इति भवति तर्हि किं भवति अव इत्यस्य स्थाने ऊ भवति न तदनन्तरं किं भवति अव इत्यस्य स्थाने ऊठ् भवति चेत् अ इत्यस्य वकारयोः स्थाने ऊठ् ऊ इति भवति जन ऊ इति भवति जन ऊ इति स्थिते तत्र किं भवति गुणः भवितुमर्हति तत्र वस्तुतः जन प्लस् ऊ गुणः भवितुमर्हति परन्तु भवन्तः स्मरन्ति खलु एक अपवादसूत्रम् अस्ति खलु किम् एत्येतत्यूत्सु इति सूत्रम् एत्येतत्यूत्सु इति सूत्रेण अपवादनियमः अस्ति ऊठ् प्रत्यये परे तत्र किं भवति वृद्धिरेकादेशः भवति इति अस्ति वृद्धिरेकादेशः भवति चेत् किं भवति एवं भवति जनौ इति भवति जनौ इति अस्ति प्रातिपदिकं तस्मात् किं भवति सुप्रत्ययः भवति सुप्रत्ययस्य पुनः लोप अवादेशः जनौ तत्र किं भवति जनौ इति जनौ इत्येव रूपं भवति सुप्रत्ययस्य लोपः भवति सुप्रत्ययस्य लोपः भवति चेत् किं जनौ इति रूपं भवति जनौ पश्यतु अत्र लोपः न क्षम्यतां सुप्रत्ययस्य ऋतुविसर्गे तत्र किं भवति जनौः इति जनौः जनौः सिद्धरूपं कथं भवति जनौः जनावौ जनावः इति सिद्धरूपं भवति जनौः यदा औ भवति चेत् जनौ औ तत्र आवादेशः भवति जनावौ इति भवति जनावौ जनावः इति सिद्धरूपं जनौः जनावौ जनावः औकारान्त शब्दः एवं तस्य प्रक्रिया भवति अन्य उदाहरणानि अपि केवलम् एकवारम् उपरि पश्यामः मू मुवौ मुवः एवमेव सुमूः सुम्वौ सुम्वः
मू इति अस्ति, मू इति कमस्ति, मू इति कः धातुः अस्ति, मू इति किं भवितुमर्हति? मव इति धातुः। मव, मव धातु भवति, मव धातु भवति, तत्रापि एवमेव मव धातोः अर्थः कः? मव बन्धने, मव धातु मव बन्धने इति धातु, मव धातु बन्धनार्थे अस्ति, मवति बन्धनं करोति इत्यर्थे मवति मवतः मवन्ति इति तत्र सिद्धरूपमस्ति। मवसि मवतः मवथ मवामि मवावः मवामः इति मवति मव धातु। तर्हि मव धातोः अपि एवमेव प्रक्रिया भवति। मव धातोः किं भवति, मूः इति रूपं भवति न, मा व इति माव इति धातु विप्पु प्रत्ययः समानम्, अन्य सर्वं समानं भवन्तः स्वयं कर्तुं शक्नुवन्ति। अकार उकारयोः तत्र किं भवति, मू इति भवति खलु, मू इति भवति, तस्मात् सुप्रत्ययः भवति, द्वितीयविसर्गे मूः इति सिद्धरूपं भवति। मूः मूवौ मूवः इति सिद्धरूपं भवति। सुमूः इति सुपूर्वकम् अवधातु, सुपूर्वकम् अवधातु भवति चेत् सुमू इति भवति। अत्र केवलम् एक उपसर्गः योजनीयः, सु तत्र एवं भवति, सु मू सु इति भवति, सुमूः इति सिद्धरूपं भवति। तत्र सु सु मू इति भवति, रैट्, सुमूः इति सिद्धरूपं भवति, एवं सुमूः इति भवति। सुमूः सुमूः सुम्वौ सुम्वः इति। इदानीम् इतोपि अन्तिममेकं स्मरणं, राल्लोपः इति सूत्रं स्मारयति। राल्लोपः 2655, राल्लोपः इति षष्ठाध्यायस्य सूत्रं। तत्र किं भवति, तत्र राल्लोपः इति क्विचलोः किङिति च्वोः इति सर्वम् अनुवर्तते। तत्र नियमं पश्यामः, रेभादुत्तरयोः च्वोः लोपः भवति कौ परतौ चलादौ किङिति च परतः। समानं तदेक एकप्रकरणे एव एतानि सूत्राणि आयान्ति। रेभादुत्तरयोः च्वोः अर्थात् रेभादुत्तरयोः च्वोः इति चकारस्य लोपः भवति, चकारस्य लोपविधायकं सूत्रम् अस्ति। रेभादुत्तरयोः चकारवकारयोः लोपः भवति कौ परतः इति। रेभादुत्तरयोः कस्य, च्वोः चकारस्य वकारयोः, चकारवकारयोः इति अस्ति। तर्हि तत्र पश्यामः उदाहरणेन मूर्छा, मूर्छा इति अस्ति, मूर्छा, मूः मुरौ मुरः, मूर्छा, मूर्छायाः मूर्छा भवति यस्य, मूर्छा मोहन समुच्छ्राययोः इति अस्ति धातु। कः धातुः अस्ति, मूर्छा इति धातुः अस्ति। मूर्छा इति धातुः अस्ति, मोह, पश्यतु, मूर्छ मोह समुच्छ्राययोः इति तत्र एवम् उदाहरणं, मूर्च्छति, मूर्च्छति इति सिद्धरूपं भवति, मूर्च्छति मूर्च्छतः मूर्च्छति। यदा तत्र किं भवति, मोहालस्यम् इत्यादिकं भवति खलु, मूर्छितः इति वयं वदामः खलु, तस्य मूर्छा भवति इति। मूर्छा मोह समुच्छ्राययोः, अनकॉन्शियस भवति अथवा किञ्चित् तत्र शै इत्यपि अर्थे अस्ति मूर्छा, परन्तु तस्मिन् अर्थे तथा तादृश अधिकप्रयोगः नास्ति। तत्र एवमस्ति, मूर्च्छति मूर्च्छतः इति सिद्धरूपं भवति। तर्हि तत्र तस्य प्रक्रियां पश्यामः। तत्र धातुः अस्ति, कः धातुः अस्ति, तत्र मूर्छः, मूर्छ धातुः अस्ति। धातु इतः एव कॉपी पेस्ट करोमि। धातु मूलतः मूर्छ अस्ति,
तदनन्तरं दीर्घादिकं भूत्वा मुहुः इति भवति। मूलधातु मूर्छ इति अस्ति, ह्रस्वः अस्ति, तत्र मूर्छ क्युप्। पश्यतु अत्र अनेन सूत्रेण किम् उक्तं, तत्र च प्रत्ययस्य लोपः भवति इति। राल्लोपः इति सूत्रेण कस्य लोपः भवति? रेभादुत्तरस्य छकारस्य लोपः भवति। रेभादुत्तरस्य छकारस्य लोपः भवति। रेभादुत्तरस्य चकारस्य लोपः भवति चेत् किम् अवशिष्यते? मु ऋ इति अवशिष्यते। मु ऋ इति अवशिष्यते। तत्र वयं जानीमः र्वोरुबधायाः दीर्घैकः इति सूत्रेण तत्र दीर्घः भवति। र्वोरुबधायाः किं भवति? दीर्घैकः सुप्रत्ययः भवति। मूः इति अस्ति खलु, मूः मुरौ मुरः, रैट्। सुप्रत्ययः, सुप्रत्ययस्य लोपः भवति। मु अनन्तरं ऋ इति भवति, दीर्घः भवति। मु ऋ इति भवति, सुप्रत्यय रेफस्य विसर्गः मूः इति सिद्धरूपम्। सरलमस्ति। तत्र मूः मुरौ मुरः इति सिद्धरूपं भवति। तदनन्तरं पुनः इतोपि एकम् उदाहरणमस्ति, तदपि दृष्ट्वा वयम् अग्रे गन्तुं शक्नुमः। धुर्वी धूः इति उदाहरणं। धुर्वी इति धातु धुर्वी हिंसायां, तस्मात् धुर्वी इति धातु हिंसायां, हिंसार्थक धातु अस्ति। धुर्वी धूः। धू र किमस्ति धातु? धुर्व धातु न, धुर्वी हिंसायाम् इति पश्यतु। धुर्व धातु, धूर्वति, धूर्वति धूर्वतः धूर्वन्ति इति भवति। धूर्वी हिंसायाम् इति धातु अस्ति, भ्वादिगणे अस्ति। धूर्वति धूर्वतः धूर्वन्ति, धूर्वस्य धूर्वतः धूर्वथा इति सिद्धरूपं भवति। तस्मात् किं भवति? धूः इति रूपं भवति। अत्रापि एवमेवं भवति। धुर्व, तत्र रेभात् परस्य वकारस्य लोपः भवति। रेभात् परस्य वकारस्य लोपः भवति। अन्य सर्वं यथा पूर्वम् एवमेवं भवति। किमस्ति? धातु किमस्ति? ध्रुव इति धातु। ध्रुव धातु एवमेवम् अस्ति। ध्रुवधातोः केवलं एतत् ध्रुवधातु अनन्तरं क्युप् प्रत्ययः एवं तिष्ठति। तत्रापि एवं भवति, वकारस्य लोपः भवति, तर्हि धुर इति अवशिष्येत, धुर इति अवशिष्येत। तस्मात् पुनः दीर्घः भवति, तर्हि धू इति भवति। ऋ, तस्मात् सुप्रत्ययः, सुप्रत्ययस्य लोपः, तर्हि धू ऋ इत्येव शिष्यते। तदनन्तरं पुनः तस्य रेफस्य विसर्गः धूः इति सिद्धरूपं भवति। इति इदं सूत्रम् अत्र सम्पन्नम्। अग्रिमं सूत्रं प्रति वयं गच्छामः। गमः कौ इति सूत्रं। गमः क्वौ इति अग्रिमं सूत्रम्। अनुनासिकलोपविधायकं सूत्रम्, आनुषङ्गिकं सूत्रं भिन्नप्रकरणात् अस्ति। आनुषङ्गिकं सूत्रमस्ति गमः क्वौ इति। अरे सूत्र संख्या तो बड़ा सम्यक् एव अस्ति, तत्र का समस्या? 29 राल्लो सूत्र संख्या का अस्ति? 2986
गमः क्वौ इति अस्ति खलु आम् ग म गमः क्वौ गमः क्वौ इति अस्ति सूत्रं 2986 अस्ति ओ रैट् अहं 20 इति टैप् कृतवान् ओके गमः क्वौ इति अस्ति गमः क्वौ इति द्विपदं सूत्रं गमः इति षष्ठी एकवचनं गम धातोः इत्यर्थः क्वौ इति क्वि प्रत्यये परे इति अर्थः किं भवति गम अनुनासिकः इति अनुवर्तते अनुनासिकलोपः इति अनुवर्तते न लोपः इति अनुवर्तते तत्र पश्यतु अनुदात्तोपदेशवनदवति तनुनासिक लोपो झलिकिङ् इति सूत्रात् किम् अनुवर्तते अनुनासिक इति तदनन्तरं तस्मादेव सूत्रात् लोप इति तदनन्तरं पुनः स्नान्नलोपः इति नलोपः इति तत्र नलोपस्य वस्तुतः आवश्यकता न दृश्यते मकारस्यैव लोपः अस्ति तद् अनुवृत्ति किमर्थम् इति अहं न जानामि अस्तु नाम तत्र अनुवृत्ति मम दृष्ट्या नास्ति तत्र केवलम् एतदेव अनुवृत्ति अस्ति अनुदात्तोपदेशवनति तनोत्यादीनाम् अनुनासिकलोपो झलिकिङ् इति सूत्रमस्ति तेन सूत्रेण तत्र तस्मात् सूत्रात् अनुनासिकलोपः इति अनुवर्तते तावत् पर्याप्तं तेन किं भवति सूत्रार्थः एवं भवति गमः क्वौ परतः अनुनासिकलोपो भवति इति तत्र अर्थः सूत्रार्थः गमः क्वौ परतः अनुनासिकलोपो भवति इति अनुनासिकलोपो भवति इति गमः क्वौ परतः अनुनासिकलोपो भवति इति तत्र सूत्रार्थः तत्र पश्यामः किमस्ति उदाहरणम् अङ्गगत् इति उदाहरणमस्ति अङ्गगत् मनोरमायां सिद्धान्तकौमुद्यां केवलम् अनुनासिकलोपः इत्येव अस्ति बालमनोरमायाम् अनुनासिकलोपः स्यात् इति शेषपूरणमिदं तत्र अन्य सर्वं किञ्चित् विवरणं दत्तमस्ति परन्तु तं पर्याप्तं तत्र अस्माकं विषयनिमित्तं पर्याप्तमस्ति तत्र किमस्ति अङ्गं गच्छति इति अङ्गगत् अङ्गं गच्छति अङ्गराज्यं प्रति गच्छति अङ्गो नाम देशः अङ्गदेशं प्रति अङ्गं गच्छति अङ्गदेशं प्रति गच्छति इत्यर्थे अङ्गं गच्छति इति लौकिकविग्रहः यः अङ्गं गच्छति तद् अङ्ग इति भवति अङ्गं गच्छति इति अङ्ग अम प्रत्ययः अङ्गम् इति गम धातु तदनन्तरं किं भवति किप् प्रत्ययः इति अलौकिकविग्रहः तर्हि अं लोपः तत्र तत्सर्वं यथा पूर्वं किप् प्रत्ययस्य सर्वलोपः तर्हि किं भवति अङ्ग गम इति भवति अङ्गगम इति स्थिते तत्र किं भवति इदानीं गम धातोः अनुनासिकस्य लोपः भवति अनुनासिकस्य लोपः भवति चेत् किं भवति अङ्ग ग इति भवति अङ्ग ग इति भवति अर्थात् मकारस्य लोपः अङ्ग ग इति भवति इदानीं ग इति स्थिते ह्रस्वस्य पिति कृति तुक् इति भवति तत्र किं भवति ह्रस्वस्य पिति कृति तुक् इति सूत्रेण तत्र किं भवति तुक् आगमः भवति कस्य स्थाने गकारोत्तर अकारस्य तुक् आगमः भवति तुक् आगमः भवति चेत् तत्र किं भवति पुनः तुक् आगमः भवति चेत् तत्र एवं भवति तुक् आगमः भवति गकारोत्तरं तुक् आगमः भवति तर्हि अङ्ग एवं ग अङ्ग गत् इति भवति तुकागमे अनुबन्धरूपे अङ्गगत् मिलित्वा अङ्ग गत्
अंगगत इति प्रातिपदिकम् अंगगत इति प्रातिपदिकात् सुप्रत्ययः सुप्रत्ययस्य लोपे अंगगत इति अवशिष्यते अंगगत इति अवशिष्यते राइट तत्र इति सिद्धरूपं भवति अंगगत इति सिद्धरूपं भवति अत्र अंगगत इति सिद्धरूपं भवति इति एकम् उदाहरणं तत्र दत्तमस्ति एकं वार्तिकमस्ति तत्र इतोपि अपरम् एकम् एतेन सह एक वार्तिकमस्ति गमादीनाम् इति वक्तव्यम् इति तत् केवलं गमः मकारस्य लोपः इति न अन्येषां तत् किञ्चित् विस्तारः क्रियते धातोः सूत्रस्य विस्तारः क्रियते किञ्चित् प्रपञ्चः क्रियते केवलं गमधातोः मकारस्य लोपः इति अनुनासिकलोपः इति न अन्येषामपि गम आदीनाम् अन्येषामपि धातूनां किं भवेत् इति अन्येषामपि धातूनाम् एवम् अनुनासिकस्य लोपः भवति इति वक्तव्यम् इति सूत्रस्य वार्तिकस्य अर्थः गमादीनामपि वक्तव्यम् इति अस्ति कौ किं गवादीनामपि किं कौ अनुनासिकलोप इति शेषः गमादीनामपि तत्र गमादीनामपि तत्र किं भवति गमादीनामपि किं भवति अनुनासिकस्य लोपः भवति अनुनासिकस्य लोपः न अहमत्रैव पश्यन् अस्मि क्वौ अनुनासिकलोपः इति शेषः इति रैट् उदाहरणं तत्र पुरीतत् संयत् सुनत् इति उदाहरणत्रयं तत्र दत्तमस्ति पश्यामः तत्र प्रथमम् उदाहरणमस्ति पुरीतत् इति अस्ति पुरीतत् पुरीं तनोति इति पुरीतत् पुरी इति अत्र पुरी शब्दः हृदयस्य अन्तः कश्चन मांसभागः तस्य पुरी इत्युच्यते पुरी इति हृदयान्तर्गत मांसभागः पुरी पुरिः हृदयाख्यः मांसखण्डविशेषः इति अस्ति हृदयमित्येव एकया दृष्ट्या पुरिः हृदयाख्यः मांसखण्डविशेषः पुरिः इत्युच्यते तं तनोति अथवा आच्छादयति इत्यर्थे किं पुरीतत् इति प्रयोगः पुरीतत् हृदयम् आच्छादयति इति पुरीतत् पुरीतत् इति अस्ति हृदयम् आच्छादयति इति पुरीतत् तत्र पश्यतु पुरीतत् इति अस्ति पुरीतत् इति कथं भवति पुरीं तनोति तनुविस्तारे इति धातुः अस्ति तनुविस्तारे इति धातुः तत्पूर्वम् अस्माभिः दृष्टमस्ति पुरीविस्तारे इति तत्र पश्यामः वयं किं भवति पुरी इति भवति तनुविस्तारे पुरी अनन्तरं पुरी अम तदनन्तरं किं तनु धातु तनु धातोः पुनः किं भवति क्युप् प्रत्ययः इति अलौकिकविग्रहः अलौकिकविग्रहः एवं प्रत्ययः भवति पुरी अम तनु क्युप् तत्र किं भवति अनुनासिक गमादीनाम् इति अनुनासिकलोपः इति गमादीनामपि अनुनासिकलोपः वक्तव्यः इति कृत्वा तत्र किं भवति पुरी अनन्तरं त इति भवति पुरी त इति भवति पुरी त इति भवति तस्मात् पुनः तुक्कागमः तुक्कागमः भवति चेत् तत्र किं भवति पुरी तत् इति भवति पुरी तत् इति भवति तत्र एकक्षणं पश्यामः
पुरी तत् इति प्रातिपदिकं पुरी तत् इति भवति पुरी तत् इति स्थिते तत्र एकं सूत्रमस्ति नाहि वृति वृषि इति सूत्रमस्ति खलु तत्र एकं सूत्रमस्ति एकक्षणं पश्यामः वयं हि इति न हि वृति वृषि व्यधि रुचि साहितानिषु क्वौ इति एकं सूत्रमस्ति पश्यतु न हि वृति वृषि व्यधि रुचि साहि तनुषु इति सूत्रेण तत्र किं भवति किप् प्रत्यये परे पूर्वपदस्य दीर्घविहतायकं सूत्रमस्ति न हि वृति वृषि व्यधि रुचि साहि तनि इत्येतेषु किप् प्रत्ययान्तेषु उत्तरपदेषु पूर्वपदस्य दीर्घः भवति संहितायां विषये इति अस्ति दीर्घः भवति संहितायां विषये इति अस्ति तर्हि तत्र किं भवति पूर्वपदस्य दीर्घः भवति पूर्वपदस्य दीर्घः इति पूर्वपदं नाम पुरी इति अस्ति पूर्वपदस्य दीर्घः नाम किं भवति पुरी इति दीर्घः भवति अनन्तरं पुरी तत् पुरी तत् इति अस्ति तस्मात् पुनः सुप्रत्ययः सुप्रत्ययस्य लोपे पुरी तत् इति तत्र सिद्धरूपं भवति पुरी तत् इति सिद्धरूपं भवति राइट पुरी तत् इति अस्ति तदनन्तरं पुनः पुरी तत् एवमेव अन्य उदाहरणानि अपि द्रष्टव्यानि भवन्ति संयत् इति अपरम् उदाहरणम् अस्ति संयत् संयत् इति यम यम उपरमे इति धातु यम उपरमे इति धातोः तत्र संयच्छति इति विग्रहं संयच्छति इति संयत् संयच्छति इति संयत् इति भवति केवलं किं भवति सा म इति उपसर्गः सम इति उपसर्गः सम इति उपसर्गपूर्वक किं भवति कः धातुः यम धातुः यम उपरमे सम यम इदानीं किं भवति सम यम इति स्थिते तत्र गामादीनाम् इति वक्तव्यम् इति सूत्रेण यम मकारस्य लोपः भवति तर्हि किं भवति संय इति भवति एवं भवति संय संय तस्मात् तुक् संयत् अभवत् रूपं संयत् इति भवति ह्रस्वस्य प्रीतिकृति तुक् इति संयत् इति भवति एवं सुनत् इति अपरम् अस्ति सुनत् इति नमु नमु इति धातु अस्ति नमु नमु धातु एकवारं स धातु इतः पूर्वं न आगतं न अनन्तरं मु न एतत् पश्यतु नाम प्रयोगे नाम भवति पश्यतु नमति इति अस्ति परन्तु धातुः परिचयः अस्माभिः न कृतः नमति नमतः नमन्ति पश्यतु नाम प्रह्वत्वे शब्दे च टू सल्यूट टू ग्रीट टू रेस्पेक्ट टू बेंड टू साउंड इत्यादि अर्थेषु किं भवति नमति नमतः नमन्ति नमसि नमथः नमथ नमामि नमावः नमामः इति भवति तत्र तत्रापि एवमेव अस्ति नम धात्वादेः नः नः इति भवति तर्हि नम इत्येव भवति तत्र सम उपसर्गपूर्वक किं भवति सु उपसर्गपूर्वक नम इति भवति नम एवं तदनन्तरं किप् एवं भवति सुनम सुन्न इति भवति तदनन्तरं किप् प्रत्ययः एवं किप् प्रत्यये सति किप् प्रत्ययः तत्र सु अनन्तरं न इति अवशिष्येत
एवम् अवशिष्येत तस्मात् किं भवति तुक् प्रत्ययः भवति सुनत् इति रूपं भवति रैट् अभवत् अग्रे गच्छामः एतावदस्ति अत्र उदाहरणानि अधिकानि सन्ति इतोपि एकं वार्तिकमस्ति ऊच गमादीनाम् इति वक्तव्यं लोपश्च इत्यपि अस्ति ऊच गमादीनाम् इति वक्तव्यं लोपश्च इति अस्ति तत्र एवमस्ति ऊच गमादीनाम् उपधायाः ऊभावश्चेति वक्तव्यम् इति अपर एकवार्तिकमस्ति किमस्ति तत्र गमादिधातूनाम् उपधायाः स्थाने ऊ आदेशः भवति अनुनासिकलोपः अपि भवति इति तत्र इतोपि वार्तिकमस्ति गमादिधातूनाम् उपधायाः स्थाने ऊ आदेशः तदनन्तरं किं भवति अनुनासिकस्य लोपः च तत्र उदाहरणं पश्यतु अग्रे गूः इति उदाहरणम् अग्रे गूः अग्रे भ्रूः इति उदाहरणद्वयं दत्तमस्ति गमधातुः अस्ति अग्रे गच्छति इति अस्ति अग्रे गच्छति अग्र इति शब्दः अग्र इति शब्दः भवति अग्रे गच्छति इति अग्राङ्गी तत्र अलुक् समासः अस्ति अग्रे गच्छति इति अलुक् समासः भवति तस्मात् नी प्रत्ययः अस्ति तत्र नी प्रत्ययः अस्ति चेत् तत्र अग्रे इति अग्राङ्गी अनन्तरं गम धातु अनन्तरं किप् अत्र किप् प्रत्ययस्य लोपः अग्रे इति भवति अलुक् समासः तर्हि अग्रे इत्येव भवति अग्रे मकारस्य लोपः अनेन वार्तिकेन अनुनासिकस्य लोपः उपधायाः अकारस्य स्थाने ऊकार आदेशः च तर्हि किं भवति अग्रे गू इति भवति अग्रे गू इति शब्दः निष्पन्नः इति प्रातिपदिकं निष्पन्नम् अग्रे गू इति प्रातिपदिकं तस्मात् सुप्रत्ययस्य ऋत्वे विसर्गे अग्रे गूः इति सिद्धरूपं भवति अग्रे गूः इति एवमेवं भ्रमति इत्यर्थे भ्रू धातुः अस्ति खलु भ्रम धातुः अस्ति अग्रे भ्रमति इति अर्थे तत्रापि एवमेवं भवति अग्रे समानम् अग्रे पुनः किं भवति भ्रम धातु एवमेवं भवति अग्रे भ्रम धातु अग्रे एवमेव समानम् अग्रे अनन्तरं किं भवति भ्रू इति भवति एवं भवति अग्रे भ्रू इति मकारस्य लोपः अकारस्य स्थाने ऊकारादेशः एवं अग्रे भ्रूः इति सुप्रत्ययऋत्वे विसर्गे अग्रे भ्रूः इति सिद्धरूपं भवति एवं तद् विषयः अत्र समाप्तः पश्यामः अग्रे स्तः कः कच इति अस्ति अग्रिमं सूत्रम् इदानीं वयं तृतीय अध्यायस्य पुनः इदानीं किप् प्रत्ययः समाप्तः नास्ति अस्ति अग्रे परन्तु अत्र कप् प्रत्ययः अपि विधीयते स्तः कच इति सिद्धरूपं स्तः कच स्तः कच इति त्रिपदं सूत्रम् स्तः कच इति त्रिपदं सूत्रम् पंचमी स्तः इति स्था धातोः इति पंचमी एकवचनं क लुप्तविभक्तिकं प्रथमा लुप्तप्रथमा विभक्तिकं कः इति च अव्ययम् स्तः इति अनन्तरं कः इति अनन्तरं चः इति तत्र चात् चकारग्रहणात् किप् अपि भवति चकारग्रहणात् किप् अपि भवति इति तत्र सुबन्धे उपपदे उपसर्गयुक्तं वा उपसर्ग न युक्तं वा स्था धातोः कप् प्रत्ययः भवति चकारात् किप् प्रत्ययः अपि भवति स्था धातु ष्ठा गति निवृत्तौ इति धातुः अस्ति वयं जानीमः पूर्वं दृष्टवन्तः ष्ठा इति अस्ति मूलधातु परन्तु तत्र षकारस्य सकारः भवति
तर्हि सकारस्य शकारस्य शकारस्य सकारः भवति ठकारस्य ठकारः भवति निमित्तापाये नैमित्तिकस्यापि अपायः इति नियमः। तर्हि स्था धातु स्था धातोः तत्र किं भवति तत्र शंस्थः इति उदाहरणं शं तिष्ठति सुखपूर्वकं यः निवासं करोति सः शंस्थः शं तिष्ठति शम इति मंगलम सुखरूपम इत्यर्थः शम तत्र किं भवति शम तिष्ठति शंस्था शम इति अव्ययमस्ति शम शम इति भवति शम इति भवति शम धातु शम इति शम इति अव्ययं तस्मात् स्था धातु भवति शम स्तः कच इति सूत्रेण तत्र किं भवति कप् प्रत्ययः भवति एवं कप् प्रत्ययः भवति स्था धातु कप् प्रत्ययः तत्र किं भवति स्तः कच इति सूत्रेण तत्र किं भवति कप् प्रत्यये परे आकारस्य स्थाने आतो लोप इति च इति सूत्रेण तत्र किं भवति लोपः भवति आतो लोप इति च इति सूत्रेण तत्र धातोः तत्र आकारस्य लोपः भवति तर्हि किं भवति शम शम अनन्तरं स्थ इति भवति तत्र आकारस्य लोपः भवति खलु पूर्वम् आकारस्य कथं भवति प्रक्रिया आकारस्य लोपः भवति स्थ भवति तदनन्तरं तत्र पूर्वतनं तत्र कप् प्रत्ययस्य ककारोत्तर अकारः तत्र अस्ति एवं किं भवति शं स्थ इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययस्य ऋत्वे विसर्गे शंस्थ इति तत्र शंस्थः इति प्रातिपदिकं भवति इति सिद्धरूपं भवति शंस्थः इति तत्र भवति अन्यथा शंस्थाः इति भवति किप्पु भवति चेत् शंस्थाः इति भवति रूपद्वयं भवति खलु किप्पु प्रत्ययः भवति चेत् किं भवति सर्वलोपी अस्ति किप्पु प्रत्ययः सर्वलोपी अस्ति इति कृत्वा तत्र किम् अवशिष्येत शम स्था तर्हि शंस्था इति अर्थे तत्र किं भवति शंस्थाः इति सिद्धरूपं भवति तत्र इति रूपद्वयं तत्र समाप्तम् इति तावत्पर्यन्तम् अस्ति सुप्यजातौ निनिस्ताच्छील्ये इति अग्रिमं सूत्रम् सुप्यजातौ निनित्ताच्छील्ये इति अस्ति सूत्रम् किञ्चित् दीर्घसूत्रमस्ति विवरणमपि किञ्चित् दीर्घमस्ति तत्र पश्यामः वयं सुप्यजातौ निनिस्ताच्छील्ये इति पदच्छेदः कथं भवति सुपि सप्तमी एकवचनम् अजातौ सप्तमी एकवचनं निनिहि इति प्रत्ययः प्रथमा एकवचनं ताच्छील्ये इति सप्तमी एकवचनं ताच्छील्ये अर्थे इति सुपि इति अनुवर्तते पुनः अपि कृत् इति च तत्र एवमस्ति अजात्यर्थे सुपि धातोः निनि न सुपि अनुवर्तनस्य आवश्यकता नास्ति अस्तु सुपि इत्यत्र अस्ति तत्र किमस्ति न जातिः अजातिः तस्याम् इति अजातौ इति अस्ति विग्रहवाक्यं पश्यामः न जातिः अजातिः अजातौ तस्याम् इति अजातौ सः इति सः शीलं यस्य सः तच्छीलः सः शीलं सः शीलमिति सः इति धात्वर्थः भवति तत्र यः धात्वर्थः भवति सः तर्हि सः शीलं यस्य सः तच्छीलः तस्य भावः ताच्छील्यं तस्मिन् ताच्छील्ये इति अस्ति सुपि सप्तम्यन्तं तत्र अस्ति तत्र सप्तम्यन्तम् अजातौ सप्तम्यन्तं निनि प्रथमान्तं ताच्छील्ये इति तत्र तस्य विवरणमस्ति एतावत् विवरणमस्ति सूत्रविवरणं वयं श्वः कुर्मः अजात्यर्थे सुपि धातोः निनिः स्यात् ताच्छील्ये द्योत्ये निनि प्रत्यय विधायकं सूत्रम्
इति तस्य तावत्पर्यन्तमेव इदानीं वदामि। एतस्य विवरणं वयं श्वः पश्यामः। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।